सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। श्रीमच्छङ्करविरचितं श्रीगणेशप्रातः स्मरणस्तोत्रम्। अस्मिन् स्तोत्रे त्रयः श्लोकाः सन्ति। श्लोकार्थं जानीमः। प्रथमः श्लोकः। प्रातः स्मरामि गणनाथमनाथ बन्धुं सिन्दूरपूरपरिशोभित गण्डयुग्मम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डमाखण्डलादिसुरनायक वृन्दवन्द्यम्। अनाथबन्धुं सिन्दूरपूरपरिशोभित गण्डयुग्मम् उद्दण्डविघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यं गणनाथम् अहं प्रातः स्मरामि। अहं गणनाथं स्मरामि। गणनाथं गणानां नाथः तं गणपतिं गणनायकं स्मरामि। अहं गणनाथं कदा स्मरामि? प्रातः स्मरामि। कीदृशं गणनाथम्? अनाथबन्धुं सिन्दूरपूरपरिशोभित गण्डयुग्मम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यं गणनाथम् अहं प्रातः स्मरामि। अनाथबन्धुं नास्ति नाथः आश्रयः येषां ते अनाथाः अनाथानां बन्धुः तम् येषाम् अन्यः आश्रयः नास्ति तेषां बन्धुः तम्। सिन्दूरपूरपरिशोभितगण्डयुग्मं रक्तवर्णचूर्णविशेषः सिन्दूरं सिन्दूरपूरेण सिन्दूरभरेण सिन्दूरप्रवाहेन परिशोभितम् अलङ्कृतं सुन्दरं गण्डयुग्मं कपोलयुगलं। गण्डप्रदेशः अरुणप्रभया शोभते। उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् उद्दण्डः प्रचण्डः उद्दण्डाः विघ्नाः तेषां विघ्नानां परिखण्डने सर्वनाशने चण्डः तीक्ष्णः समर्थः इति वा दण्डः यस्य अथवा विघ्नवारणाय स्वयं दण्डरूपेण वर्तते। तीव्रविघ्नानामपि नाशने तीक्ष्णदण्डयुतं विघ्नवारिणम् उद्दण्डविघ्नपरिखण्डन चण्डदण्डं प्रातः स्मरामि। आखण्डलादिसुरनायकवृन्दवन्द्यम् आखण्डलः इन्द्रः आखण्डलादिसुरनायकवृन्दैः वन्द्यम् इन्द्रप्रभृतीनां देवश्रेष्ठानां वृन्दैः समूहैः वन्द्यम् अभिवन्द्यं वन्दनीयं पूज्यम् सर्वदेव नमस्कृतं गणनाथम् अहं प्रातः स्मरामि प्रभाते ध्यायामि। प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डमाखण्डलादिसुरनायकवृन्दवन्द्यम्। द्वितीयः श्लोकः। प्रातर्नमामि चतुराननवन्द्यमानमिच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय। चतुराननवन्द्यमानम् इच्छानुकूलम् अखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं विलासचतुरं शिवयोः पुत्रं शिवाय प्रातः
नमामि। चतुरानन वन्द्यमानं चतुराननेन वन्द्यमानं चतुर्मुखेन ब्रह्मणा सेव्यमानम् इच्छानुकूलम् अखिलं च वरं ददानम् इच्छानुकूलम् अभीष्टानुसारं वाञ्छानुसारम् अखिलं च समस्तं च सकलं च वरं ददानं वरदं तं तुन्दिलं तुन्दिलः स्थूलोदरः विशालजठरं तुन्दं विशालम् उदरमस्ति अस्येति तुन्दिलः इलच् प्रत्ययान्तः शब्दः लम्बोदरं नमामि द्विरसनाधिपयज्ञसूत्रम् द्विरसनः सर्पः द्वे रसने जिह्वे यस्य सर्पाणां जिह्वाग्रभागो द्विधा विभक्तोऽस्ति लेलिहानो द्विरसनो गोकर्णः कञ्चुकी तथा इति अमरे द्विरसनानाम् अधिपः द्विरसनाधिपः नागराजः अनन्तः सः एव यज्ञसूत्रं यज्ञोपवीतं यस्य तं नागयज्ञोपवीतिनं विलासचतुरं विलासे चतुरः तं विघ्ननिवारणादिषु विविधेषु विलासेषु समर्थम् शिवयोः पुत्रं शिवस्य शिवायाः च शिवयोः तनयम् उमामहेश्वरयोः सूनुं शिवाय प्रातः अहं नमामि शिवाय मङ्गलाय कल्याणार्थं प्रातः प्रभाते अहं नमस्करोमि प्रातर्नमामि चतुराननवन्द्यमानमिच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय तृतीयः श्लोकः प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य अभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनम् ईश्वरस्य सुतम् अहं प्रातः भजामि अभयदं खलु अभयं भयराहित्यम् अभयं ददातीति अभयदं भयाभावप्रदम् अभयं खलु भक्तशोकदावानलं भक्तानां शोकस्य दावानलः दावः वनं दावोद्भवः अनलः अग्निः दावानलः अरण्याग्निः सर्वं नाशयति तद्वत् गणेशः भक्तानां समस्ततापनाशकोऽस्ति गणविभुं गणानां विभुः तं गणाधिपं गणपतिं गणेशं वरकुञ्जरास्यं कुञ्जरः गजः मतङ्गजो गजो नागः कुञ्जरो वारणः करी इति अमरे नामानि हास्यं वदनं वक्त्रास्ये वदनं तुण्डमाननं लपनं मुखं वरं श्रेष्ठं मनोहरं वरकुञ्जरास्यं यस्य तं सुन्दर गजमुखम् अज्ञानकाननविनाश हव्यवाहम् अज्ञानमेव काननं तस्य विनाशने हव्यवाहः अग्निः तं हव्यं वहति इति हव्यवाहः अग्निः भक्तानाम् अज्ञानविदाहिनम् उत्साहवर्धनम् आलस्यं दूरीकृत्य कर्मोन्मुखं करोति कर्मसु उत्साहवर्धकम् ईश्वरस्य सुतं परमेश्वरपुत्रम् ईशानसूनुम् ईश्वरः सर्व ईशानः इति अमरकोशे नामानि अहं प्रातः भजामि प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम्
अज्ञानकाननविनाशनहव्यवाहमुत्साहवर्धनमहं सुतमीश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। पुमान् प्रयतः पवित्रः धर्माद्यर्थं प्रयत्नं कृतः जनः सदा निरन्तरं साम्राज्यदायकम् ऐश्वर्यदायकं समस्तराज्यं साम्राज्यं सार्वभौमत्वम् इत्यर्थः। साम्राज्यदायकं पुण्यं पुण्यदायकम् इदं श्लोकत्रयं प्रातः उत्थाय सततं पठेत् निरन्तरं पठेत्। यः प्रतिदिनं प्रातः इदं श्लोकत्रयं भक्त्या पठति सः सर्वैश्वर्यसम्पन्नो भवेत् इत्यर्थः। गणाधिपतये नमः इति श्रीमच्छङ्करभगवतः कृतौ श्रीगणेशप्रातः स्मरणस्तोत्रं सम्पूर्णम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।